संयुक्तनिकायः प्रथमं संयुक्तं प्रथमः वर्गः विमोक्षसूक्तम् श्रावस्तिनिदानम् अथ खलु अन्यतमा देवता अतिक्रान्तायां रात्र्याम् अतिक्रान्तवर्णा केवलकल्पं जेतवनम् अवभास्य भगवन्तम् उपसङ्क्रम्य भगवन्तम् अभिवाद्य एकान्ते अस्थात् एकान्ते स्थिता खलु सा देवता भगवन्तम् एतद् अवोचत् जानासि नो त्वं मादृश सत्त्वानां विमोक्षं प्रमोक्षं विवेकम् इति जानामि खलु अहम् आयुष्मन् सत्त्वानां विमोक्षं प्रमोक्षं विवेकम् इति यथा कथं पुनः त्वं मादृश जानासि सत्त्वानां विमोक्षं प्रमोक्षं विवेकम् इति नन्दीभगपरीक्षयात् संज्ञाविज्ञानसंशयात् वेदनानां निरोधादुपशमाच्च एवं खल्वहम् आयुष्मन् जानामि सत्त्वानां विमोक्षं प्रमोक्षं विवेकम् इति।